कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री सत्यनारायण व्रतकथा अथ पंचमोऽध्यायः। श्रुतवाच अथान्यच्च प्रवक्ष्यामि शृणुध्वं मुनिसत्तमाः। आसीत् तुङ्गध्वजो राजा प्रजापालनतत्परः। प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवापसः। एकदा सवनं गत्वा हत्वा बहुविधान् पशून् आगत्य वटमूलं च दृष्ट्वा सत्यस्य पूजनम् गोपाः कुर्वन्ति सन्तुष्टा भक्तियुक्ताः सबान्धवाः। राजा दृष्ट्वा तु दर्पेण न गतो न ननामसः। ततो गोपगणाः सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वे यथेप्सितं। ततः प्रसादं संत्यज्य राजा दुःखमवापसः। तस्य पुत्रशतं नष्टं धनधान्यादिकं च य सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम्। अतस्तत्रैव गच्छामि यत्र देवस्य पूजनं। मनसा तु विनिश्चित्य ययौ गोपालसन्निधौ। ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृपः। सत्यदेवप्रसादेन धनपुत्रान्वितोऽभवत्। यलोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ। यारिदं कुरुते सत्यव्रतमपरलं दुर्लभम्। शृणोति च कथां पुण्यां भक्तियुक्तः फलप्रदां। धनधान्यादिकं तस्य भवेत् सत्यप्रसादतः। दरिद्रो लभते वित्तं बद्धो मुच्येत बन्धनात्। भीतो भयात् प्रमुच्येत सत्यमेव न संशयः। ईप्सितं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत्। इति वः कथितं विप्राः सत्यनारायणव्रतं। यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विशेषतः कलियुगे सत्यपूजा फलप्रदा। केचित् कालं वदिष्यन्ति सत्यमीशं तमेव च। सत्यनारायणं केचित् सत्यदेवं तथा परे। नानारूपधरो भूत्वा सर्वेषामीप्सितप्रदं। भविष्यति कलौ सत्यव्रतरूपी सनातनः। श्रीविष्णुना धृतं रूपं सर्वेषामीप्सितप्रदं। यारिदं पठते नित्यं शृणोति मुनिसत्तमाः। तस्य नश्यन्ति पापानि सत्यदेवप्रसादतः। व्रतं येस्तु कृतं पूर्वं सत्यनारायणस्य च तेषां त्वपरजन्मानि कथयामि मुनीश्वराः। शतानन्दो महाप्राज्ञः सुदामा ब्राह्मणो ह्यभूत्। तस्मिन् जन्मनि श्रीकृष्णं ध्यात्वा मोक्षमवापः। काष्ठभारवहो भिल्लो गुहराजो बभूवः। तस्मिन् जन्मनि श्रीरामं सेव्य मोक्षं जगाम वै। उल्कामुखो महाराजो नृपो दशरथोऽभवत्। श्रीरङ्गनाथं सम्पूज्य श्रीवैकुण्ठं तदागमत्। धार्मिकः सत्यसन्धश्च साधुर्मूरध्वजोऽभवत्। देहार्थं क्रककैश्चित्वा दत्त्वा मोक्षमवापः। तुङ्गध्वजो महाराजः स्वायम्भुवोऽभवत् किल। सर्वान् भागवतान् कृत्वा श्रीवैकुण्ठं तदागमत्। भूत्वा गोपाश्च ते सर्वे ब्रजमण्डलवासिनः। निहत्य राक्षसान् सर्वान् गोलोकं तु तदायुः। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणकृतकथायां पञ्चमोत्सवः।